श्रीमदानंदतीर्थ भगवत्पादाचार्यो नमो नमः। शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। आपदापमहत्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो अथ सप्तविंशः सर्गः। नमामि। विदानां विधिनाशनं द्विषतां कालदण्डन्तं रामचन्द्रं नमाम्यहम्। मनोज्जपं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वादात्मजं वानरयूथमुख्यं श्रीरामदूतं सरसा नमामि। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम्। अथ रामायणे आदिकाव्ये श्रीमद् रामायणे आदिकाव्ये सप्तविंशः सर्गः। इत्युक्ताः सीतया घोरा राक्षस्यः क्रोधमूर्च्छिताः काश्चिज्जग्मुस्तदाख्यातुं रावणस्य तरस्विनः। ततः सीतामुपागम्य राक्षस्यो घोरदर्शनाः पुनः परुषमेकार्थमनर्थार्थमथाब्रुवन् अद्येदानीं तवानार्ये सीते पापविनिश्चये राक्षस्यो भक्षयिष्यन्ति मांसमेतद्यथा सुखम्। सीतां ताभिरनार्याभिर्दृष्ट्वा सन्तर्जितां तदा राक्षसी त्रिजटा वृद्धा शयाना वाक्यमब्रवीत् आत्मानं खादता नार्या न सीतां भक्षयिष्यथ जनकस्य सुतामिष्टां स्नुषां दशरथस्य च। स्वप्नो ह्यद्य मया दृष्टो दारुणो रोमहर्षणः राक्षसानामभावाय भर्तुरस्याभवाय च। एवमुक्तास्त्रिजटया राक्षस्यः क्रोधमूर्च्छिताः सर्वा एवाब्रुवन् भीतास्त्रिजटां तामिदं वचः। कथयस्व त्वया दृष्टः स्वप्नोऽयं कीदृशो निशि तासां श्रुत्वा तु वचनं राक्षसीनां मुखाच्युतं वाच वचनं काले त्रिजटा स्वप्नसंश्रितम्। गजदन्तमयीं दिव्यां शिबिकामन्तरिक्षगां युक्तां हंससहस्रेण स्वयमास्थाय राघवः शुक्लमाल्याम्बरधरो लक्ष्मणेन सहागतः। स्वप्ने चाद्य मया दृष्टा सीता शुक्लाम्बरावृता सागरेण परिक्षिप्तं श्वेतं पर्वतमास्थिता रामेण संगता सीता भास्करेण प्रभा यथा राघवश्च मया दृष्टश्चतुर्दन्तं महागजम् आरूढशैलसङ्काशं चचार सह लक्ष्मणः। ततस्तौ नरशार्दूलौ दीप्यमानौ स्वतेजसा शुक्लमाल्याम्बरधरौ जानकीं पर्युपस्थितौ। ततस्तस्य नगस्याग्रे ह्याकाशस्थस्य दन्तिनः भर्त्रा परिगृहीतस्य जानकी स्कन्धमाश्रिता। भर्तुरङ्कात् समुत्पत्य ततः कमललोचना चन्द्रसूर्यौ मया दृष्टा पाणिना परिमार्जति। ततस्ताभ्यां कुमाराभ्यामास्थितः स गजोत्तमः सीतया च विशालाक्ष्या लङ्काया उपरि स्थितः। पाण्डुरर्षभयुक्तेन रथेनाष्टयुजा स्वयं इहोपयातः काकुत्स्थः सीतया सह भार्यया लक्ष्मणेन सह भ्रात्रा सीतया सह वीर्यवान् आरुह्य पुष्पकं दिव्यं विमानं सूर्यसन्निभम्। उत्तरां दिशमालोक्य जगाम पुरुषोत्तमः एवं स्वप्ने मया दृष्टो रामो विष्णुपराक्रमः लक्ष्मणेन सह भ्रात्रा सीतया सह राघवः। न हि रामो महातेजाः शक्यो जेतुं सुरासुरैः राक्षसैर्वापि चान्यैर्वा स्वर्गः पापजनैरिव। रावणश्च मया दृष्टः क्षितौ तैलसमुक्षितः रक्तवासाः पिबन्मत्तः करवीरकृतस्रजः। विमानात् पुष्पकादद्य रावणः पतितो भुवि
कृष्यमाणस्त्रिया दृष्टो मुण्डः कृष्णाम्बरः पुनः रथेन खरयुक्तेन रक्तमाल्यानुलेपनः पिबंस्तैलं हसन् नृत्यन् भ्रान्तचित्ताकुलेन्द्रियः गर्दभेन ययौ शीघ्रं दक्षिणां दिशमास्थितः पुनरेव मया दृष्टो रावणो राक्षसेश्वरः पतितो वाक्षिरा भूमौ गर्दभात् भयमोहितः सहसोत्थाय सम्भ्रान्तो भयार्तो मदविह्वलः उन्मत्तैव दिग्वासा दुर्वाक्यं प्रणपन् बहु दुर्गन्धं दुस्सहं घोरं तिमिरं नरकोपमं मलपङ्कं प्रविश्याशु मग्नस्तत्र स रावणः कण्ठे बद्ध्वा दशग्रीवं प्रमदा रक्तवासिनी कालीकर्दमलिप्ताङ्गी दिशं याम्यां प्रकर्षति एवं तत्र मया दृष्टः कुम्भकर्णो निशाचरः रावणस्य सुताः सर्वे दृष्टास्तैलसमुक्षिताः वराहेण दशग्रीवः शिंशुमारेण चेन्द्रजित् उष्ट्रेण कुम्भकर्णश्च प्रयाता दक्षिणां दिशम् एकस्तत्र मया दृष्टः श्वेतच्छद्र विभीषणः शुक्लवाल्याम्बरधरः शुक्लगन्धानुलेपनः शङ्खदुन्दुभिर्घोषैर्नृत्तगीतैरलङ्कृतः आरुह्य शैलसङ्काशं मेघस्तनितनिश्वरम् चतुर्दन्तं गजं दिव्यमास्ते तत्र विभीषणः चतुर्भिः सचिवैः सार्धं वैहाय समुपस्थितः समाजश्च मया दृष्टो गीतवारिद्रनिस्वनः पिबतां रक्तमाल्यानां रक्षसां रक्तवाससां लङ्काचेयं पुरी रम्या सवाजिरथकुञ्जरा सागरे पतिता दृष्टा भग्नगोपुरतोरणा लङ्का दृष्टा मया स्वप्ने रावणेनाभितरक्षिता दग्धा रामस्य दूतेन वानरेण तरस्विना पीत्वा तैलं प्रनृत्ताश्च प्रहसन्त्यो महास्वनाः लङ्कायां भस्मरूक्षायां प्रविष्टा राक्षसस्त्रियः कुम्भकर्णादयश्चेमे सर्वे राक्षसपुङ्गवाः रक्तं निवसनं गृह्य प्रविष्टा गोमयह्रदे अपगच्छतनस्य ध्वं सीतामापसराघवः घातयेत् परमामर्षि सर्वैः सार्धं हि राक्षसैः प्रियां बहुमतां भार्यां वनवासमनोरतां भर्त्सितां तर्जितां वापि नानुमंस्यति राघवः तदलं क्रूरवाक्यैर्वः सान्त्वमेवाभिधीयताम् अभियाचाम वैदेहीम् एतद्धि मम रोचते यस्यामेवं विधः स्वप्नो दुःखितायां प्रदृश्यते सा दुःखैर्विविधैर्मुक्ता प्रियं प्राप्नोत्यनुत्तमम् भर्त्सितामपि याचध्वं राक्षस्यः किं विवक्षया राघवाद्धिभयं घोरं राक्षसानामुपस्थितम् प्रणिपात प्रसन्ना हि मैथिली जनकात्मजा अलमेषा परित्रातुं राक्षस्यो महतो भयात् अपि चास्या विशालाक्ष्या न किञ्चिदुपलक्षये विरूपमपि चाङ्गेषु सुसूक्ष्ममपि लक्षणम् छाया वैगुण्यमात्रं तु शङ्के दुःखमुपस्थितम् अदुःखार्हामिमां देवीं वैहायसमुपस्थिताम् अर्थसिद्धिं तु वैदेह्याः पश्याम्यहमुपस्थिताम् राक्षसेन्द्रविनाशं च विजयं राघवस्य च निमित्तभूतमेतत्तु श्रोतुमस्या महत्प्रियं दृश्यते च स्फुरच्चक्षुः पद्मपत्रमिवायतम् ईशच्च हृषितो वास्या दक्षिणायाह्य दक्षिणः अकस्मादेव वैदेह्या बाहुरेकः प्रकम्पते करेणुहस्तप्रतिमः सव्यश्चोरुरनुत्तमः वेपमानः सूचयति राघवं पुरतस्थितम् पक्षी च शाखानिलयं प्रविष्टः पुनः पुनश्चोत्तमसान्त्ववादी सुस्वागतां वाचमुदीरयानः पुनः पुनश्चोदयतीव हृष्टः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे 27 सर्गः।
अथ सप्तविंशः सर्गः। अथ अष्टाविंशः सर्गः। सा राक्षसेन्द्रस्य वचो निशम्य तद्रावणस्याप्रियमप्रियार्ता सीता वितत्रास यथा वनान्ते सिंहाभिपन्ना गजराजकन्या। सा राक्षसी मध्यगता च भीरुर्वाग्भिर्भृशं रावणतर्जिता च कान्तारमध्ये विजने विसृष्टा बालेव कन्या विललापसीता। सत्यं वतेदं प्रवदन्ति लोके नाकालमृत्युर्भवतीति सन्तः यत्राहमेवं परिभर्त्स्यमाना जीवामि किञ्चित् क्षणमप्यपुण्या। सुखाद्विहीनं बहुदुःखपूर्णमिदं तु नूनं हृदयं स्थिरं मे विशीर्यते यन्न सहस्रधाद्यवज्राहतं शृङ्गमिवाचलस्य। नैवास्ति दोषो मम नूनमत्र वध्याहमस्या प्रियदर्शनस्य भावं न चास्याहमनुप्रदातुमलं द्विजो मन्त्रमिवाद्विजाय नूनं ममाङ्गान्यचिरादनार्यः शस्त्रैश्चितैश्छेत्स्यति राक्षसेन्द्रः। तस्मिन्ननागच्छति लोकनाथे गर्भस्थजन्तोरिव शल्यकृन्तः। दुःखं वतेदं मम दुःखितायामासौ चिरायाधिगमिष्यतो द्वौ बद्धस्य वध्यस्य तथा निशान्ते राजापराधादिव तस्करस्य। हारामहालक्ष्मणः सुमित्रे हाराम मातः सह मे जनन्या एषा विपद्याम्यहमल्पभाग्या महार्णवेन उरिव मूढवाता। तरस्विनौ धारयता मृगस्य सत्त्वेन रूपं मनुजेन्द्रपुत्रौ नूनं विशस्तौ मम कारणात् तौ सिंहर्षभौ द्वाविव वैद्युतेन। नूनं स कालो मृगरूपधारी मामल्पभाग्यां लुलुभे तदानीं यत्रार्यपुत्रं विससर्ज मूढा रामानुजं लक्ष्मणपूर्वजं च। हाराम सत्यव्रत दीर्घबाहो हा पूर्णचन्द्रप्रतिमानवक्त्र हा जीवलोकस्य हितः प्रियश्च वध्यां न मां वेत्सि हि राक्षसानाम्। अनन्यदैवत्वमियं क्षमा च भूमौ च शय्या नियमश्च धर्मे पतिव्रता त्वं विफलं ममेदं कृतघ्नेष्विव मानुषाणाम्। मोघो हि धर्मश्चरितो मयायं तथैकपत्नी त्वमिदं निरर्थम्। या त्वां न पश्यामि कृशा विवर्णा हीना त्वया सङ्गमने निराशा। पितुर्निदेशं नियमेन कृत्वा वनान्निवृत्तश्चरितौ रतश्च स्त्रीभिस्तु मन्ये विपुले क्षणाभिस्त्वं रंस्यसे वीतभयः कृतार्थः। अहं तु राम त्वयि जातकामा चिरं विनाशाय निबद्धभावा मोघं चरित्वा च तपोव्रतं च त्यक्ष्यामि दिग्जीवितमल्पभाग्या। सा जीवितं क्षिप्रमहं त्यजेयं विषेण शस्त्रेण शितेन वापि विषस्य दाता न हि मेऽस्ति कश्चित् शस्त्रस्य वा वेश्मनि राक्षसस्य। इतीव देवी बहुधा विलप्य सर्वात्मना राममनुस्मरन्ती प्रवेपमाना परिशुष्कवक्त्रा नगोत्तमं पुष्पितमाससाद। शोकाभितप्ता बहुधा विचिन्त्य सीताधवेण्योद्ग्रधनं गृहीत्वा उद्बध्य वेण्योद्ग्रधनेन शीघ्रमहं गमिष्यामि यमस्य मूलम्। उपस्थिता सा मृदु सर्वगात्री शाखां गृहीत्वा धनगस्य तस्यास्तु रामं प्रविचिन्तयन्त्या रामानुजं स्वञ्च कुलं शुभाङ्ग्याः। शोकानिमित्तानि तथा बहूनि धैर्यार्जितानि प्रवराणि लोके प्रादुर्निमित्तानि तदा बभूवुः पुराणि सिद्धान्युपलक्षितानि।
इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे 28 सर्गः। अथ 28 सर्गः। सा राक्षसेन्द्रस्य वचो 29 सर्गः। तथागतां तां व्यथितामनिन्दितां जपेत हर्षां परिदीनमानसां शुभां निमित्तानि शुभानि भेजिरे नरं श्रिया जुष्टमिवोपजीविनः तस्याः शुभं वाममराळपक्ष्मराजीवृतं कृष्णविशालशुक्लम् प्रास्पन्दतैकं नयनं शुकेश्यामीनाहतं पद्ममिवाभिताम्रम् भुजश्च चार्वञ्चितपीनवृत्तः परार्थ्यकालादरुचन्दनार्हः अनुत्तमेनाध्युषितः प्रियेण चिरेण वामः समवेपताशु गजेन्द्रहस्तप्रतिमश्च पीनस्तयोर्द्वयोः संहतयोः सुजातः प्रस्पन्दमानः पुनरूरुरस्य रामं पुरस्तात् स्थितमाचचक्षे शुभ्रं पुनर्हेमसमानवर्णमीषद्रजोध्वस्तमिवामलाक्ष्याः वासस्थितायाः शिखराग्रदत्याः किञ्चित् परिस्रंसदचारुगात्र्याः एतैर्निमित्तैरपरैश्च शुभ्रोः सम्बोधिता प्रागपि साधुसिद्धैः वातातपक्लान्तमिव प्रणष्टं वर्षेण बीजं प्रतिसञ्जहर्ष तस्याः पुनर्बिम्बफलाधरोष्ठं स्वक्षिभ्रुकेशान्तमराळपक्ष्मा वक्त्रं बभासे सितशुक्लदंष्ट्रं राहोर्मुखात् चन्द्रैव प्रमुक्तः सा वीतशोकाव्यपनीततन्द्रीशां तज्ज्वरा हर्षविवृद्धसत्त्वा अशोभतार्या वदनेन शुक्ले शीतांशुना रात्रिरिवोदितेन इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे 29 सर्गः। अथ 29 सर्गः। अथ 29 सर्गः। हनुमानपि विक्रान्तः सर्वं शुश्रावतत्त्वतः सीतायास्त्रिजटायाश्च राक्षसीनां च तर्जनम् अवीक्षमाणस्तां देवीं देवतामिव नन्दने ततो बहुविधां चिन्तां चिन्तयामास वानरः यां कपीनां सहस्राणि सुबहून्ययुतानि च दिक्षु सर्वासु मार्गन्ते सेयमासादिता मया चारेण तु सुयुक्तेन शत्रोः शक्तिमवेक्षत गूढेन चरता तावदवेक्षितमिदं मया राक्षसानां विशेषश्च पुरी चेयमवेक्षिता राक्षसाधिपतेरस्य प्रभावो रावणस्य च युक्तं तस्याप्रमेयस्य सर्वसत्त्वदयावतः समाश्वासयितुं भार्यां पतिदर्शनकाङ्क्षिणीम् अहमाश्वासयाम्येनां पूर्णचन्द्रनिभाननाम् अदृष्टदुःखां दुःखार्तां दुःखस्यान्तमगच्छतीम् यद्यप्यहमिमां देवीं शोकोपहतचेतनाम् अनाश्वास्य गमिष्यामि दोषवद्गमनं भवेत् गते हि मयि तत्रेयं राजपुत्री यशस्विनी परित्राणमविन्दन्ती जानकी जीवितं त्यजेत् मया च स महाबाहुः पूर्णचन्द्रनिभाननः समाश्वासयितुं न्याय्यः सीतादर्शनलालसः निशाचरीणां प्रत्यक्षमनर्हं चापि भाषणं कथं नु खलु कर्तव्यमिदं कृच्छ्रगतो ह्यहम् अनेन रात्रिशेषेण यदि नाश्वास्यते मया
सर्वधा नास्ति सन्देहः परित्यक्ष्यति जीवितम् रामश्च यदि पृच्छेन्मां किं मां सीता ब्रवीद्वचः किमहं तं प्रतिब्रूयामसम्भाष्य सुमध्यमाम् सीता सन्देशरहितं मामितस्त्वरयागतं निर्दहेदपि काकुत्स्थः क्रुद्धस्तीव्रेण चक्षुषा यदि चोद्योजयिष्यामि भर्तारं रामकारणात् व्यर्थमागमनं तस्य ससैन्यस्य भविष्यति अन्तरं त्वहमासाद्य राक्षसीनामिह स्थितः शनैराश्वासयिष्यामि सन्तापबहुलामिमाम् अहं त्वतितनुश्चैव वानरश्च विशेषतः वाचं चोदाहरिष्यामि मानुषीमिह संस्कृताम् यदि वाचं प्रदास्यामि द्विजातिरिव संस्कृताम् रावणं मन्यमाना मां सीता भीता भविष्यति वानरस्य विशेषेण कथं स्यादभिभाषणम् अवश्यमेव वक्तव्यं मानुषं वाक्यमर्थवत् मया सान्त्वयितुं शक्या नान्यधेयमनिन्दिता सेयमालोक्य मे रूपं जानकी भाषितं तथा रक्षोभिस्त्रासिता पूर्वं भूयस्त्रासं गमिष्यति ततो जातपरित्रासा शब्दं कुर्यान्मनस्विनी जानमाना विशालाक्षी रावणं कामरूपिणम् सीतया च कृते शब्दे सहसा राक्षसी गणः नानाप्रहरणो घोरः समेयादन्तकोपमः ततो मां सम्परिक्षिप्य सर्वतो विकृताननाः वधे च ग्रहणे चैव कुर्युर्यत्नं यथा बलम् गृह्य शाखाः प्रशाखाश्च स्कन्धांश्चोत्तमशाखिनां दृष्ट्वा विपरिधावन्तं भवेयुर्भयशङ्किताः मम रूपं च सम्प्रेक्ष्य वने विचरतो महत् राक्षस्यो भयवित्रस्ता भवेयुर्विकृताननाः ततः कुर्युः समाह्वानं राक्षस्यो रक्षसामपि राक्षसेन्द्रनियुक्तानां राक्षसेन्द्रनिवेशने ते शूलशक्तिनिस्त्रिंश विविधायुधपाणयः आपतेयुर्विमर्देऽस्मिन् वेगेनोद्विग्नकारिणः समृद्धस्तैस्तु परितो विधवन् रक्षसां बलम् शक्नुयां न तु सम्प्राप्तुं परं पारं महोदधेः मां वा गृह्णीयुराप्लुत्य बहवः शीघ्रकारिणः स्यादियं चागृहीतार्था मम च ग्रहणं भवेत् हिंसाभिरुचयो हिंस्युरिमां वा जनकात्मजां विपन्नं स्यात् ततः कार्यं रामसुग्रीवयोरिदम् उद्देशे नष्टमार्गेऽस्मिन् राक्षसैः परिवारिते सागरेण परिक्षिप्ते गुप्ते वसति जानकी विशस्ते वा गृहीते वा रक्षोभिर्मयि संयुगे नान्यं पश्यामि रामस्य साहाय्यं कार्यसाधने विमृशंश्च न पश्यामि योहते वै वानरः शतयोजनविस्तीर्णं लङ्घयेत महोदधिम् कामं हन्तुं समर्थोऽस्मि सहस्राण्यपि रक्षसां न तु शक्ष्यामि सम्प्राप्तुं परं पारं महोदधेः असत्यानि च युद्धानि संशयो मे न रोचते कश्च निःसंशयं कार्यं कुर्यात् प्राज्ञः स संशयम् एष दोषो महान् हि स्यान् मम सीताभिभाषणे प्राणत्यागश्च वैदेक्या भवेदनभिभाषणे भूताश्चार्था विनश्यन्ति देशकालविरोधिताः विक्लबं दूतमासाद्यतमः सूर्योदये यथा अर्थानर्थान्तरे बुद्धिर्निश्चितापि न शोभते घातयन्ति हि कार्याणि दूताः पण्डितमानिनः न विनश्येत् कथं कार्यं वैक्लव्यं न कथं भवेत् लङ्घनं च समुद्रस्य कथं नु न वृथा भवेत् कथं नु खलु वाक्यं मे शृणुयान्नोद्विजे तव इति सञ्चिन्त्य हनुमांश्चकारमतिमान्मतिम् राममक्लिष्टकर्माणं स्वबन्धुमनुकीर्तयन् नैनामुद्वेजयिष्यामि तद्बन्धुगतमानसाम् इक्ष्वाकूणां वरिष्ठस्य रामस्य विदितात्मनः शुभानि धर्मयुक्तानि वचनानि समर्पयन् श्रावयिष्यामि सर्वाणि मधुरां प्रब्रुवन् गिरम्
श्रद्धास्यति यथा हीयं तथा सर्वं समादधे इति स बहुविधं महानुभावो जगतिपतेः प्रमदामवेक्षमाणः मधुरमवितथं जगादवाक्यं द्रुमविटपान्तरमास्थितो हनूमान् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे 30 सर्गः।